नमो नमः, अहमस्मि मयूरी। अपि जानन्ति भवन्तः विश्वस्य महत्तमः कोशः कः इति? इदमेव ज्ञातुम् अद्य अहम् उपस्थितास्मि डेक्कन् कॉलेज मानित विश्वविद्यालये। एतत् विद्यापीठं भारतस्य प्राचीन प्रमुख संस्थासु तृतीयम्। विद्यापीठस्य अस्य स्थापना 21-18 वर्षे जाता। अस्य विद्यापीठस्य स्थापना संस्कृत पाठशाला रूपेण अभवत्। ततः परम् एतत् डेक्कन् कॉलेज इति नामना ख्यातिं गतम्। संस्कृतेन सहैव अन्येषां विषयाणामपि पाठनम् अत्र आरब्धम्। बालगंगाधर तिलकः गुरुदेव रांगणे, द्वारकानाथ कोटणे सह, आरजी भंडारकरः, प्राध्यापकः किलहौर महोदयः इत्यादयः विश्वख्यातिं गताः महाभागाः अस्य विद्यापीठस्य एव छात्राः आसन्। 48-1900 वर्षे अस्य विद्यापीठस्य निर्देशकः संस्कृतपण्डितः एवं विश्वविख्यातः भाषाशास्त्रज्ञाः प्राध्यापकाः सुमित्र मंगेशकर्त्री महोदयाः आसन्। इत्येतैः अस्य ऐतिहासिक तत्वाधारितस्य संस्कृतकोशस्य संकल्पना कृता। एतत्पूर्वं कोशान्तरसत्त्वभिः संस्कृतस्य एतादृशः कोशः नासीत्। जगति अल्पीयासानामेव भाषाणाम् ऐतिहासिकतत्त्वाधारितकोशः वर्तते, तत्रापि संस्कृतस्य अयं कोशः अद्वितीयः एव। विश्वस्मिन् ऑक्सफोर्ड आङ्ग्लकोशः सर्वत्र विख्यातः। अयं कोशः 100+ वर्षेभ्यः प्रसिद्धिं गतः एवं अत्यन्त बृहत् अपि, किन्तु अस्य अपेक्षया अपि अयं संस्कृतस्य कोशः आकारेण त्रिगुणितः। अस्य मुख्य कारणं तु संस्कृतस्य प्रायः 5,000+ वर्षीया परम्परा। अस्यां परम्परायां विद्यमानग्रन्थेषु 63 विषयेषु प्रायः 1,500 ग्रन्थाः कोशनिर्माणाय चिताः। अन्ये कोशाः नाम ब्योथ्लिङ्ग्, रोथ् इत्येताभ्यां प्रकाशितः एकः संस्कृत जर्मन भाषाकोशः अस्ति। तदनु सर मोनियर मोनियर विलियम्स महोदयेन निष्पादितः अपरः संस्कृतांग्लभाषाकोशः अस्ति, तथा च आप्टे महोदयेन अपि प्रकाशितः एकः संस्कृतांग्लभाषाकोशः विद्यते। एतेषु कोशेषु संस्कृतस्य सर्वे ग्रन्थाः न समाविष्टाः, इत्युक्ते वेदात् आरभ्य अद्यतनग्रन्थपर्यन्तं ये ग्रन्थाः सन्ति तेषां सर्वेषां समावेशः अत्र न। परम् अत्र कोशे वेदात् आरभ्य सर्वे ग्रन्थाः प्रतिशाखं ये सम्भूताः, प्रतिकालं ये उद्भूताः, तेषां सर्वेषां समावेशः अत्र कोशे विद्यते। 1,500 ग्रन्थेषु संगृहीतः संस्कृतशब्दार्णवः सुरक्षितरूपेण अस्मिन् कोशागारे स्थापितः। पश्यामः अस्य संरचनाम्। अयम् अस्माकं कोशागारः। अत्र 500+ पुस्तकेभ्यः 15,00,000 शब्दाः 1-कोटि-संख्यायुतेषु सन्दर्भपत्रेषु संगृहीताः सन्ति। अस्मिन् प्रकोष्ठे शब्दसङ्ग्रहः अयम् अकारादिक्रमेण स्थापितः। तत्र प्रथमतः शब्दपत्रं वर्तते, तस्य पृष्ठे सन्दर्भपत्राणि विषयानुसारेण स्थापितानि। एतादृशस्य बृहत् प्रकल्पस्य कृते धनस्य महती आवश्यकता अस्ति। केन्द्रीयसंस्कृतविद्यापीठद्वारा केन्द्रसर्वकारेण तथा महाराष्ट्रराज्यसर्वकारेण अस्य कोशस्य मिलित्वा धनव्यवस्थितिः क्रियते। किन्तु एतादृशः महान् कोशः अनुदानेन विना प्रवर्तयितुं नैव शक्यते। अतः केन्द्रशासनस्य राज्यशासनस्य च पदानाम् आपूर्तिः अनुदानं च समयानुसारेण अपेक्षेते एव। एतावत्पर्यन्तम् एषः कोशः ग्रन्थरूपेण एव प्रकाशितः, किन्तु इदानीं केन्द्रीय DST प्रकल्पसहायेन अचिरं कोशोऽयम् आन्लैन् माध्यमेन उपलभ्यते।
अनेन अत्यंत सुलभतया सर्वेषां कृते अस्य कोशस्य उपलब्धिः जगति सर्वत्र भवेत्। एतदर्थं विशेष तांत्रिक साहाय्यं सीडेक पुणे इत्यनेन क्रियते। अद्वितीयः अयं कोशः संस्कृते विद्यमान ज्ञान संपत्तिं प्रकाशयति। एतादृश कोशस्य कृते महान् प्रयत्नः अपेक्षते।